ओम श्री गणेशाय नमः। अथ श्री उच्छिष्ट गणेश स्तोत्रम्। देव्युवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजोटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ते वाचां निमित्तं स निमित्तमाद्यं पदं त्रिलोक्यां मददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठति भक्त्या
समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः। देव्युवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजोटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ते वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यां मददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात्
इमां स्तुतिं यः पठति ह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः। देव्युवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजोटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधा विभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ते वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्या मददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः
स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः। देव्युवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजोटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ते वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यां मददस्तु तेनां
सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः। देव्युवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजोटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ते वाचां निमित्तं स निमित्तमाद्यं
पदं त्रिलोक्यामददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः। देव्युवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजोटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदातं विश्वेश्वरं वाग्भिरभिष्टुवन्ते
वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यां मददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठतीह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः। देव्युवाच नमामि देवं सकलार्थदं तं सुवर्णवर्णं भुजगोपवीतं गजाननं भास्करमेकदन्तं लम्बोदरं वारिभवासनं च केयूरिणं हारकिरीटजुष्टं चतुर्भुजं पाशवराभयानि श्रेणिं च हस्तं गणपं त्रिनेत्रं सचामरस्त्रियुगलेन योक्तं षडक्षरात्मानमनल्पभूषं मुनीश्वरैर्भार्गवपूर्वकैश्च संसेवितं देवमनाथकल्पं रूपं मनोज्ञं शरणं प्रपद्ये वेदान्तवेद्यं जगतामधीशं देवादिवन्द्यं सुकृतैकगम्यं स्तम्भेरमास्यं ननु चन्द्रचूडं विनायकं तं शरणं प्रपद्ये भवाख्यदावानलदह्यमानं भक्तं स्वकीयं परिषिञ्चते यः गण्डश्रुताम्भोभिरनन्यतुल्यं वन्दे गणेशं च तमोरिनेत्रं शिवस्य मौलावलोक्य चन्द्रं सुषुण्डया मुग्धतया स्वकीयं भग्नं विषाणं परिभाव्य चित्ते आकृष्टचन्द्रो गणपोऽवतान्नः पितुर्जटाजोटतटे सदैव भागीरथी तत्र कुतूहलेन विहर्तु कामः स महीध्रपुत्र्या निवारितः पातु सदा गजास्यः लम्बोदरो देवकुमारसङ्घैः क्रीडन् कुमारं जितवान् निजेन करेण चोत्तोल्यननर्तरम्यं दन्तावलास्यो भयतः सपायात् आगत्य योच्चैर्हरिणाभिपद्मं ददर्श तत्राशुकरेण तच्च उद्धर्तुमिच्छन् विधिवादवाक्यं मुमोच भूत्वा चतुरो गणेशः निरन्तरं संस्कृतदानपट्टे लग्नां तु गुञ्जद्भ्रमरावलीं वै तं श्रोत्रतालैरपसारयन्तं स्मरेद्गजास्यं निजहृत्सरोजे विश्वेशमौलिस्थितजह्नुकन्या जलं गृहीत्वा निजपुष्करेण हरं सलीलं पितरं स्वकीयं प्रपूजयन् हस्तिमुखः सपायात् स्तम्भेरमास्यं घुसृणाङ्गरागं सिन्दूरपूरारुणकान्तकुम्भं कुचन्दनाश्लिष्टकरं गणेशं ध्याये स्वचित्ते सकलेष्टदं तं सभीष्ममातुर्निजपुष्करेण जलं समादाय कुचौ स्वमातुः प्रक्षालयामास षडास्य पीतौ स्वार्थं मुदेशौ कलभाननोऽस्तु सिञ्चामनागं शिशुभावमाप्तं केनापि सत्कारणतो धरित्र्यां वक्तारमाद्यं नियमादिकानां लोकैकवन्द्यं प्रणमामि विघ्नम् आलिङ्गितं चारुरुचा मृगाक्षा सम्भोगलोलं मदविह्वलाङ्गं विघ्नौघविध्वंसनसक्तमेकं नमामि कान्तं द्विरदाननं तं हेरम्ब उद्यद्रविकोटिकान्तः पञ्चाननेनापि विचुम्बितास्यः मुनीन् सुरान् भक्तजनाश्च सर्वान् सपातुरथ्यासु सदा गजास्यः द्वैपायनोक्तानि सनिश्चयेन स्वदन्तकोट्या निखिलं लिखित्वा दन्तं पुराणं शुभमिन्दुमौलिस्तपोभिरुग्रं मनसा स्मरामि क्रीडातटान्ते जलधाविभास्ये वेलाजले लम्बपतिः प्रभीतः विचिन्त्य कस्येति सुरास्तदा तं
विश्वेश्वरं वाग्भिरभिष्टुवन्ते वाचां निमित्तं सनिमित्तमाद्यं पदं त्रिलोक्यां वददस्तु तेनां सर्वैश्च वन्द्यं न च तस्य वन्द्यः स्थाणुः परं रूपमसौ सपायात् इमां स्तुतिं यः पठति ह भक्त्या समाहितप्रीतिरतीव शुद्धः संसेव्यते चेन्दिरया नितान्तं दारिद्र्यसङ्घं सविदारयेन्नः श्रीरुद्रयामलतन्त्रे हरगौरी संवादे उच्छिष्टगणपतिस्तोत्रम्। अथ श्रीगणपतिरक्षा कवचम्। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रेममूर्तिं कामपूर्तिं चराचरहृदयस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं। प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। दिव्यतेजं कविराजं योगी जनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं। पञ्चमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। प्रेममूर्तिं कामपूर्तिं चराचरहृदयस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं। प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्। दिव्यतेजं कविराजं योगी जनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष माम्।
प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं पंचमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। तरुणी लभते वरं च प्रीत्यार्थे लभते प्रेमं विद्यार्थे लभते विद्यां च मोक्षार्थे लभते धामम् अर्थार्थे लभते अर्थं च कामार्थे लभते कामम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। प्रेममूर्तिं कामपूर्तिं चराचरहृदयस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। दिव्यतेजं कविराजं योगी जनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं पंचमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। तरुणी लभते वरं च प्रीत्यार्थे लभते प्रेमं विद्यार्थे लभते विद्यां च मोक्षार्थे लभते धामम् अर्थार्थे लभते अर्थं च कामार्थे लभते कामम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। प्रेममूर्तिं कामपूर्तिं चराचरहृदयस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। दिव्यतेजं कविराजं योगी जनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं।
हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं पंचमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। प्रेममूर्तिं कामपूर्तिं चराचरहृदयस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं। प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। दिव्यतेजं कविराजं योगी जनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं पंचमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। प्रेममूर्तिं कामपूर्तिं चराचरहृदयस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं। प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। दिव्यतेजं कविराजं योगी जनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं
विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं। पंचमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं। विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं। विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम्। अर्थार्थी लभते अर्थं च कामार्थी लभते कामम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं। रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं। लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। प्रेममूर्तिं कामपूर्तिं चराचरहृदयस्पन्दनं मन्त्रमुग्धं पापदग्धं अग्रपूज्य देववन्दनं। प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। दिव्यतेजं कविराजं योगीजनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं। विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं। पंचमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं। विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं। विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम्। अर्थार्थी लभते अर्थं च कामार्थी लभते कामम्। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं। रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं। लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। प्रेममूर्तिं कामपूर्तिं चराचरहृदयस्पन्दनं मन्त्रमुग्धं पापदग्धं अग्रपूज्य देववन्दनं। प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं। हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां। दिव्यतेजं कविराजं
योगी जनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं पंचमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां पार्वतेयं महाकायं रिद्धिसिद्धिवरदायकं गणपतिं निधिपतिं सर्वजनलोकनायकं रुद्रप्रियं यज्ञकायं नमामि हे दीर्घकायकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां एकदन्तं कृपानन्तं सर्वाङ्गसुन्दरदर्शनं वक्रतुण्डं दिव्यरिण्डम् अपूर्वमङ्गलस्पर्शनं लम्बोदरं पीताम्बरं नमामि हे रोमहर्षणं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां प्रेममूर्तिं कामपूर्तिं चराचरहृदयस्पन्दनं मन्त्रमुग्धं पापदग्धम् अग्रपूज्य देववन्दनं प्रथमेशं श्रीगणेशं नमामि हे गौरीनन्दनं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां दिव्यतेजं कविराजं योगी जनात्मकारकं शिवानन्दं पराद्वन्द्वं भावप्रदप्रेमधारकं विघ्ननाशं दीर्घश्वासं नमामि हे गर्वमारकं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां प्रथमं मयूरेश्वरं द्वितीयं सिद्धिविनायकं ततश्च बल्लालेश्वरम् अस्ति वरदविनायकं पंचमं चिन्तामणिदेवं षष्ठं च गिरिजात्मजं विघ्नेश्वरं महागणपतिं नमामि अष्टदेवं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां तरुणी लभते वरं च प्रीत्यार्थी लभते प्रेमं विद्यार्थी लभते विद्यां च मोक्षार्थी लभते धामम् अर्थार्थी लभते अर्थं च कामार्थी लभते कामं हे गजानन गिरिजानन्दन रक्ष मां देव रक्ष मां श्रीकृष्णदास विरचितं गणपतिरक्षा कवचं गणेशार्पणमस्तु। ओं गं गणपतये नमः।